तच्चक्षुर्देवहिनं पुरस्ताच्छुक्रमुच्चरतु पश्येम शरदशतं देवेम शरदशतं नन्दाम शरदशतं मोदाम शरदशतं भवाम शरदशतं शृणुभाम शरदशतं प्रभ्रभाम अजीरास्याम शरदशतं सूर्यं दृशे यौरगान्मदोन्नमः विभ्राजमानस्तरिरस्य मध्यात् समावृषभो लोहिताक्षसूर्यो विपश्चिन्मनसा पुनादो ब्रह्मणस्तोदन्यभिब्रह्मणानेस्तो ब्रह्मणावपनमसिधारितेयं पृथिवे ब्रह्मणा महेधारितमेनेन महदन्तरिक्षं तदेवाञ्जनहं ते दत्तहत्कारयाणि मामद्दे गोधिविश्रुततो मेधामनीषे माविषदागो समेजे भूतस्य भव्यस्यावरुद्धि सर्वमायुरयानि आभिर्गेर्भिर्यदतो न ओणमाप्यायय हरिवो वर्धमानः यथास्तो द्रुभ्यो बहिगोत्रारुदासि भूयुक्तभागो अधते स्यामा ब्रह्मप्रावादिष्पदं नमासीत् ॐ शान्तिः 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 तच्छंयो नावृणे सहना भवतच्छंयो नावृणीमहे गातं यज्ञाय गातं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं यजाजुषेषजं शन्नो अस्तु द्विपदे संयदुष्पदे ॐ शान्तिः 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 अन्वादित्यामीर्जा प्रजामायुर्जनं च ॐ शान्तिः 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 शन्नाभित्रश्यं वरुणः शन्नो भवत्वर्यमः शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुद्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ मित्रोऽसि वरुणोऽसि समहं विश्वैर्देवैः क्षत्रस्य नाभिरसि क्षत्रस्य योनिरसि श्योनामासीद सुषदामासीद मात्वा हि गुंसीद् मामा हि गुंसीद् निषधारघृतं ततो वरुणः तेजसे ब्रह्मवत्तसायाभिषिञ्जामि देवस्य त्वासविदुःप्रसवे अश्विनोर्भूष्णोहस्ताभ्यां सरस्वत्यै भैषज्येन वीर्यायान्नाद्यायाभिषिञ्जामि देवस्य त्वासविदुःप्रसवे अश्विनोर्बाहुभ्यां भूष्णोहस्ताभ्याम् इन्द्रस्येन्द्रिये मनान प्रजया धनेन त्यागेनैके अमृतत्वमानसु नागन्निहितगुहाया वेदान्तविज्ञानसुनिश्चितार्थात् सन्न्यासयोगात् जनयशुद्धसत्त्वाः ते ब्रह्मलोके परान्तकाले परामृतात् परिमुच्यन्ते सर्वे नस्त्रं परमेश्वभूतं यत्तुत्तरेकं पुरमध्यदस्वस्थं तत्राभिरक्रङ्गगनं विशोकस्तस्मिञ्जनं तत्त्वमुपाधिनं यं यो वेदानौ स्वरः प्रोक्तो वेदान्तेन प्रतिष्ठितः तस्य प्रकृतिरेणस्य यः परः स महेश्वरः सहस्रसेनुजं देवं विश्वाक्षं विश्वसम्भुवम् विश्वं नारायणं देवमत्तरं परमन्तरं विश्वरपरमां नित्यं विश्वं नारायणगौहरं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पदं विश्वस्यात्मेश्वरगोहाश्वरगोह
शुभमच्युतं नारायणो महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मतत्त्वं नारायणपरः पद्यागोषगन्निभं तस्यान्ते सुधिरगोधोक्तं तस्तं सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वाद्यर्विश्वतो मुखः सोग्रभुग्निभजन्तिष्ठन्नारायणः सन्देहमापादलमस्तकः तस्य मध्ये वह्निशिखान्योऽध्याव्यवस्थितः सब्रह्मशशिवः सहरिश्रेन्द्रः सोऽक्षरः परमस्वराट् आदित्यो वा एष एतन्मण्डलं तपति तत्प्रजारुदस्तमृजामण्डलकोशरुजाल्लोकोधय एष एतस्मिन् मण्डलेऽत्युद्दीप्यते तानि धामानि सताम्रान् लोकोधय एष एतस्मिन् मण्डलेऽत्युषपुरुषस्तानि यजोकौषि सयजुषा मण्डलकोशयजुषाल्लोकस्यैयात्र्येव विद्यातपतिय एषोऽन्तरादित्ये हिरण्मयः पुरुषः आदित्यो मे तेजो गोबलं जगच्चक्षुश्रोत्रमात्मा मनोमन्यर्मनोपदामाप्नोदय एवं वेदेत्युपनिषदु ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 पवमानस्सुवर्जनः पवित्रेण विदर्शने यः पुनासपुनादमा पुनन्दमादेव जनाः पुनन्दमनबोधया पुनन्दविश्वायवः जातवेदः पवित्रवदु पवित्रेण पुनाहिमा शुक्रेण देवरीत्युदु अग्ने क्रत्वात्रभूमूलनु युक्ते पवित्रमर्चिषि अग्ने विदधमन्दरा ब्रह्मवेन पुनीमहे उभाभ्यां देवसमिदः पवित्रेण समेन जा इदं ब्रह्म पुनीमहे प्रभाख्याय च नम इरिण्याय च प्रवत्स्याय च नमः कृतोंशलाय च क्षयनाय च नमः कवर्तिने च पुलस्तये च नमो गोष्ठ्याय च कृष्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो नमः ओम अधोक्षजाय नमः ओम नारसिंहाय नमः ओम अच्युताय नमः ओम जनार्दनाय नमः ओम उपेन्द्राय नमः ओम हरये नमः ओम श्रीकृष्णाय नमः ओम श्रीकृष्णपरब्रह्मणे नमो नमः नानाविध परिमलपत्र पुष्पाक्षरान् समर्पयामि बलाय नमः धूपमाघ्रापयामि बलाय नमः धूपमाघ्रापयामि ओं वनस्पतिर्भवैर्दिव्यैर्नानागन्धैः सुसंयुतः आग्नेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् बलाय नमः धूपमाघ्रापयामि बलप्रमथनाय नमः ओं वयं धूर्वाभस्वदेवानामसि धूपमाघ्रापयामि सप्रभारगणे श्रीरामचन्द्रपरब्रह्मणे नमो नमः नानाविधफलाकदलीफलसहिता नारिकेल शकलान् निवेदयामि ॐ ज्ञानाय स्वाहा ॐ दानाय स्वाहा ॐ ज्ञानाय स्वाहा ॐ दानाय स्वाहा ॐ समानाय स्वाहा ताम्बूलं समर्पयामि नीराजनम् ॐ वेदाहमेदं पुरुषं महान्तं नमस्कुमारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा धुवनैरास्ते प्राणं जगराजं याधिश्रीर्याजनो गृहे लक्ष्मीरास्वस्यामखेदयामासनं गृहामसि श्रीराजनं दर्शयामि श्रीमद्रमारमण गोविन्द गोविन्द जय श्रीराम जय जय श्रीराम ओम राजाधराजाय प्रसन्नदाहिने नमो वयं वै श्रवणाय गुग्महे समे कामान् कामकामाय मह्यं कामे
कुबेरेश्वरो मे श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यं ॐ तत्सर्वम् ॐ तत्पुरो नमः तश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वैहत्कारस्त्वमिन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं त्वं ज्योतिरसमृतं ब्रह्मभूर्भुवस्सुमनोमीशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवान्नागरधाय विद्महे सीतावल्लभाय धीमहि रामचन्द्रः प्रचोदयात् जनकजायै विद्महे रामभद्रयै धीमहि तन्नः सीताः प्रचोदयात् दाशरथाय विद्महे रामानुजाय धीमहि तन्नो लक्ष्मणः प्रचोदयात् आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् वेदोक्तमन्त्रपुष्पं समर्पयामि कृतेन अभिषेकेन भगवान् सर्वात्मकः सर्वं श्रीसपरिवारसमेत श्री सीतारामचन्द्र परब्रह्मार्पणमस्तु। जय श्री राम। जय श्री राम। जय श्री राम। భక్తులందరికీ విజ్ఞప్తి, ఇప్పటితో అభిషేకం కార్యక్రమం అభిషేకం ఘట్టం పూర్తి. ఉపస్తరణం మే ప్రజాయే పశూనాం ప్రజాయే పశూనాం ఏభ్యస్తమ్మా దేవా అవంతు శోభాయే పితరోనుమదంతు. ओम शांति शांति शांति। ओम गोविंदा। जय श्री राम। जय श्री राम। जय श्री राम। ओम शन्नो वातः पवतां मातरिश्वा शन्नस्तपतु सूर्यः अहानिशं भवन्तु नश्य गोरात्रिः प्रतिधीयताम् शिमुषानो व्युच्यते समादित्य उदेधुनः शिवानः सन्दमा भव स्मृणेका सरस्वती माते व्योमसन्दृशी इडायैवास्त्व शिवास्तु मध्वास्तु मन्तो भूयास्मम वास्तोष्टिस्मश्च वास्तु स भूयाद्योऽस्मान् द्वेष्टि किञ्च भयन् विस्मः प्रतिष्ठासि प्रतिष्ठावन्तो भूयास्मम प्रतिष्ठाया।